मनुष्येण तर्जन्यी मूलगामिना संहतां रिपो हस्ताः तथा कहस्तयुज्यते। नाट्यारम्भे वैना यथाधिकारादौ पुष्पाञ्जलिकृते तथा रङ्गस्थले वर्तकेज सन्नाट्यमभिधीयते। नर्तकत्यादिकारुक्त्या हस्ताभिनयभङ्गिभिः ताले वैनायते रङ्गे यथाकाहस्तयोजनम्। बारिबाहे मेघाभिनये पराबन्धो मुखो कृत्वा कम्पमानौ च पार्श्वयोः ऊर्ध्व ऊर्ध्वम् असत्पन्तुं बारिबाहे नियोजये। वने वन्दनादि पुस्तकवनानिरूपणे अष्टौ प्रसाद्य पाष्टाभ्यां क्रमेणाभिमुखं नयन् ऊर्ध्वं सङ्कोचयन् गुरो विद्यात्वनमनिरूपणे। वहने महारण्ये ऊर्ध्वं प्रसाद्य सौहस्तु क्रमाद्ध्वं निकोचयन् पुनः प्रसाद्यसङ्कोच्य महारण्ये निजोदये। वस्तुनिषेधने मद्यानां निषेधानुकरणे पराभिमुखमुत्सङ्ग्य पताकाहस्तमग्रतः पञ्चेनाभिनयं सत्यं निषेधयति चेते। कुचस्थले समनन्दरानुकरणे पताकाहस्तौ स्थलयो विपरिभ्रामयन् स्थले स्थले निशायाम् अर्धरात्रनिरूपणे अभेमुखे भुवौ चेते दिव्यकृत्वा प्रतस्थयम् अग्रमग्रं समुत्थाप्य रात्रियोगे विजोदये। गङ्गादीनदीरूपणि वित्तानाख्यं परो कृत्वा नामपर्श्वाक्रमे च मध्यन्तं वाहयन् नीलं विद्यान् नदीनिरूपणे।